नमस्कारः। ओम यस्योपकार महिमा हिमदेव भूमौ बिभ्राजते मिहिरकान्तिरिव प्रकामम् श्रीमान् दिवाकरवर सज्जयेत् बुधेशः श्रद्धाञ्जलिं सविनयं प्रददामि तस्मै श्रद्धाञ्जलिं सविनयं प्रददामि तस्मै। श्रीमतां संस्कृत वरेण्यानाम् आचार्य दिवाकर दत्त महाभागानां राज्यस्तरीय जयंती कार्यक्रमे तेषां कृते वयं श्रद्धांजलिं यच्छामः। अस्मिन् राज्यस्तरीय कार्यक्रमे तृतीय सत्रे ये विद्वांसः विदुषयः च उपस्थिताः सन्ति तेषां स्वागतं कर्तुं परिचयं प्रदातुं च अहं निवेदयामि डॉक्टर करमचंद महाभागान्, सचिवः हिमाचल कला भाषा संस्कृति अकादमी हिमाचल प्रदेश, डॉक्टर करमचंद महाभागान् जी। स्वागतम् अत्र भवतां भवतीनां च समेषां हिमाचल कला संस्कृति भाषा अकादमी द्वारा अन्तर्जालीय माध्यमेन कार्यक्रमोऽयं समायोजितः। प्रातः 11:00 अपराह्णे च 2:00 अपि संस्कृत संगोष्ठी परिचर्चा संस्कृत कवि सम्मेलन समायोजितमासीत्। अन्तिमेस्मिन् सत्रे संस्कृत परिचर्चा शोधपत्र वाचनं काव्यपाठ गीतादिकं च भविष्यति। सत्रेऽस्मिन् डॉक्टर कृष्ण मोहन पांडेय महाभागा वक्तव्यं प्रस्तोतुम् उपस्थिताः सन्ति। एतेषाम् अहं स्वागतं विहरामि। डॉक्टर अनीता भार्गव महोदया, अनुराधा महोदया, आशा कुमारी महोदया च अद्य अस्मिन् कार्यक्रमे शोधपत्रवाचनं करिष्यन्ति। एतासामपि अहं स्वागतम् अभिनन्दनं करोमि। महिला अपि संस्कृतं सम्भाषणं कर्तुं सक्षमा सन्ति न वा इति अस्मिन् कार्यक्रमे सर्वं सिद्धं भविष्यति। अहम् आचार्य प्रवणानां विषये समयानुसारम् अनन्तरे किञ्चित् वक्तुमिच्छामि। आचार्य श्रीमान नरेंद्र महाभागा अद्य अस्मिन् कार्यक्रमे चिरं किञ्चित् कालानन्तरम् उपस्थिताः भविष्यन्ति। ते कस्मिंश्चित् कार्यक्रमे संस्कृत भारत्याः समापन समारोहे व्यस्तताः सन्ति। अहं तत्र भवतीनां च समेषां पुनश्च स्वागतं करोमि। आचार्य मनोशैलश्च मया निवेद्यन्ते यत् ते कार्यक्रमस्य सञ्चालनं करिष्यन्ति। आचार्य मनोशैल महाभागा। धन्यवादः सचिव महोदयः। आचार्य दिवाकर दत्त महाभागान् अद्य वयं स्मरामः। तेषां सिद्धान्तः आसीत् सिद्धान्तानाम् अनुकरणम् अस्माभिः करणीयं। वस्तुतः आचार्य दिवाकर दत्त महाभागः संस्कृत सेवी समाजस्य महिपः आसन्। तेषां व्यक्तित्वं तेषां कृतित्वं यथा मनुना हिमाचल प्रदेशात् प्रलयानन्तरं सृष्टेः आरम्भः कृतः आसीत्, तथैव महोदयस्य अपि चिन्तनम् आसीत् कि हिमाचलात् एव विश्वे संस्कृतं प्रसरेत्।
तस्मात् कारणात् एव महोदयेन विश्व संस्कृत परिषद इत्यस्य स्थापना अपि कृता आसीत्। तु विषये अस्मिन् आचार्य महाभागानां व्यक्तित्वं कीदृशम् आसीत्, कृतित्वं कीदृशम् आसीत्, एतत् सर्वं प्रतिपादितुम् अहं निवेदयामि डॉक्टर कृष्णमोहन पांडे महाभागान् यत् आचार्य महाभागानां कृतित्वं व्यक्तित्वं च इति विषयं प्रतिपादयिष्यन्ति पांडे महाभागाः। धन्यवादाः प्रियाः मनोजवर्याः। अकादमी धन्यवादार्हाः यत् परं विदुषः जन्म जयन्ती महोत्सवः अद्य आयोज्यते। एकं छन्दः पठित्वा स्मरामि तं। शून्यां देववरादिवाकरधरा सा श्यामला शोभते धामी राज्यवरेत्र दिव्यजननी ग्रामो हि नारायणः श्रीनारायण नामकः पितृपिता ताताश्च वै केशवः तस्मै बोधिमते नमश्च विदुषे गौरीप्रसूताय वै सम्पूर्णे खलु भारते विलसितः भूत्वा हि सम्प्रेरकः तस्येच्छा हृदये भवेत् प्रियकरं लोके सदा संस्कृतम् यस्यासीदिह जीवने सुचरिते लोके मुखं संस्कृतं वन्दे तं शिरसा दिवाकरवरं कीर्तिप्रदं मामकम्। मित्राणि, संस्कृतानुराग रञ्जित भारतजनः संस्कृतस्य आत्मतत्त्वम् आर्यभाषात्वेन अस्माकं धमनीषु प्रवाहमानं वर्तते। संस्कृतेन अस्माकम् अस्थयः सुबद्धाः भवन्ति। ततो भारतीयाः संस्कृतस्य स्वाभाविकानुरागिणो भवन्ति एव। संस्कृतानुरागिषु आचार्य दिवाकर दत्त शर्माणः ख्यातिलब्धाः। नवनवोन्मेष प्रतिभा प्रपन्नः आचार्यः संस्कृत प्रचारार्थं स्वजीवनमेव संस्कृतमयमकरोत्। न केवलं स्वस्य अपितु सन्ततीनामपि जीवनं संस्कृतमयमेव कृतवान्। संस्कृत ज्ञान परंपरायाः काचित् विशिष्टतापि चिरकालादेव दृश्यमाना वर्तते। अत्र ज्ञान विस्तार परंपरा शास्त्रेषु द्विविधा दृश्यते। एका वंश परंपरा, अपरा गुरु शिष्य परंपरा। अस्माकं वेदस्य ज्ञान परंपरायां ब्रह्मणः वशिष्ठः, वशिष्ठात् शक्तिः, शक्तेः पराशरः, पराशरात् व्यासः, व्यासात् शुकदेवः इति क्रमात् आदौ वेद पाठ परंपरा वंश परंपरा रीत्या अग्रगामिनी दृश्यते। अत्र यदा शुकदेवः ब्रह्मचारी भूत्वा वंश परंपराम् अवरोधितवान् तदा व्यासेन गुरु शिष्य परंपरा आरब्धा। आरंभे व्यासेन वेदपाठस्य 4 शिष्याः अन्वेषिताः। ततश्च वेदस्य वैशिष्ट्य दृष्ट्या विभाजनं कृत्वा शिष्येभ्यः वेदगानं दत्तम्। अर्थात आदौ शिष्यत्वेन पैल, वैशंपायन, जैमिनी, सुमन्त्वादयः समागत्य वेदज्ञानं प्राप्तवन्तः। ततः शाखा प्रशाखा रूपेण एषा ज्ञान परंपरा विश्वव्यापिनी संजाता। संस्कृत विद्याध्ययने गुरु परंपरायाः अत्यन्तं महत्वपूर्णं स्थानं वर्तते।
अतएव संस्कृतज्ञाः प्रायः एकं श्लोकं स्मरन्ति, सदाशिव समारंभां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरु परंपराम्। अस्याः एव पुष्कल ज्ञान परंपरायाः श्रेष्ठानुकर्ता आसीत् हिमाचल गौरवभूतः कुलगुरुनाम्नाख्यातः आचार्य दिवाकर दत्त शर्मा महोदयः। हिमाचल प्रदेशस्य एषा भूमि देवभूमिः आदिकालादेव संस्कृतस्य पोषकः। संस्कृतस्य महाकविः कालिदासः देवतात्मा नाम्ना स्मरत्येनम् अस्त्युत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः। तात्पर्यमिदं यत् आदिकालादेव हिमाचल प्रदेशः संस्कृत संरक्षक रूपेण ख्याति लब्धः। भारतस्य अत्यन्तम् आदरणीयं ऋषिचिन्तनम् अस्यामेव भूमौ पुष्पितं पल्लवितं विकसितं च दृश्यते। ऋषि पराशरो, व्यासः, लोमशः, माण्डव्यः, मार्कण्डेयः इत्यादि बहूनां ऋषीणां वासनेन इयं भूमिः ऋषिभूमिरपि कथ्यते। अस्यामेव ऋषिचिन्तन परम्परायां समागतोऽयं दिवाकरः। मित्राणि, सः नित्य निरंतर ज्ञानपुंज प्रकाशक रूपेण अस्माभिः स्मर्यते। हिमाचलस्य पुण्यक्षेत्रे शिमला मंडलांतर्गते धामी राज्ये नारायण निवास नामके ग्रामे श्री दिवाकर दत्तः जन्म अलभत। अयं ग्रामः संस्कृत विदुषः ग्रामः। अस्मिन् ग्रामे षट्शास्त्री पंडित नारायण दत्त नामकः अत्यंतो विख्यातः कश्चित् संस्कृतस्य परम विद्वान् अभवत्। पंडित नारायण दत्तस्य पांडित्यं संपूर्णे राज्ये ख्याति लब्धमासीत्। अतएव सर्वकारेण सह पुरस्कृतोऽपि आसीत्। अयं नारायण दत्तः श्रीयुतः दिवाकर दत्त महोदयस्य पितामहः आसीत्। परतंत्रता काले श्री नारायण दत्तः संस्कृत ध्वजावाहकः श्रूयते। तस्य कीर्ति पताका सर्वत्र विद्यमाना आसीत्। अस्य संस्कृत धुरंधरस्य नारायण दत्तस्य पुत्रः श्रेष्ठ संस्कृतज्ञः आयुर्वेदाचार्यः वैद्य वाचस्पतिः पंडित केशवानंद शर्माजी आसीत्। अस्य एव पंडित केशवानंदस्य पुत्रः आचार्य दिवाकर दत्तः। संस्कृत पाठ परंपरा अस्य कुले चिरकालादेव प्रवाहमाना श्रूयते। अस्मिन् संस्कृत संस्कार संबलित कुले जन्म प्राप्य दिवाकरः धन्यतांगतः। पितामहः संस्कृतस्य महान् पंडितः आसीत्। बहूनां विद्यार्थिनां शिक्षणं गृहे एव कारयति स्म। अतः सः श्रीमन्नारायणः नामकः पितामहः आदौ दिवाकर दत्ताय संस्कृतस्य सर्वविधं शिक्षणं गृहे एव सम्पादितवान्। आरम्भिकं सर्वविधं भाषा विधेयकं संस्कृताध्ययनं पितामहस्य संरक्षणे दिवाकर दत्तस्य सञ्जातम्। 12 वर्षेषु एव अयं दिवाकरः संस्कृत भाषायाः महत्तरं ज्ञानम् अलभत्। किन्तु बाल्यकाले एव अस्य पितामहः दैव दुर्बलत्वात् दिवङ्गतः। अतः दिवाकर दत्तस्य अध्ययनं बाधितम्। किञ्चित् कालानन्तरं येन केन प्रकारेण गृहात् बहिरागत्य शिमलायां ब्राह्मण सभा संस्कृत महाविद्यालये अध्ययनम् आरब्धम्। तत्र शास्त्री उपाधिं लब्धवान्। किञ्चित् कालानन्तरं तेजसा नहि वयः समीक्ष्यते इति शास्त्रवाक्येन तत्रत्याः गुरवः विद्यार्थिनश्च अस्य प्रतिभां नत्वा तत्रैव अध्यापनाय निवेदितवन्तः। किञ्चित् कालं यावत् सः तत्रैव छात्रान् पाठितवान्। पुनः तत्रत्याः ज्येष्ठाः अग्रे अध्ययनाय प्रेरितवन्तः तथा च अन्यत्र प्रेषितवन्तः। पुनः दिवाकर दत्तः पंजाब राज्ये, कलकत्ता नगरे, राजस्थान राज्ये एवमेव अन्येषु राज्येषु गत्वा संस्कृतस्य विविध प्रकारकम् अध्ययनं कृतवान्। तत्र आचार्य, विद्यालंकार, काव्यतीर्थ, विद्या वागीशादि उपाधिं प्राप्य पुनः गृहराज्यं समागतवान्। अध्ययनानन्तरम् अस्य वैदुष्यं संपूर्णे भारते विलसितम्। आचार्य दिवाकरः यस्यां सभायाम् उपस्थितो भूत्वा भाषणं कुर्वन्ति स्म तदा तत्रत्याः जनाः तस्य भाषण कौशलं, ज्ञान गंभीर्यं, प्रस्तुति प्रागल्भ्यं च दृष्ट्वा आश्चर्यचकिताः भवन्ति स्म। सा स्वजीवने यद् वदति स्म तदेव करोति स्म। तस्य वाग् हृदय साम्यं दृष्ट्वा उत्तम जीवन संदर्भे वक्तुं शक्यते यद् यथा चित्तं तथा वाचो, यथा वाचस्तथा क्रिया, चित्ते वाचि क्रियायाञ्च साधूनामैकरूपता। आचार्यस्य शास्त्रेषु पाण्डित्यम् अत्यन्तं गम्भीरमासीत्। तस्य वाग् व्यवहार शैलीं दृष्ट्वा जनाः मोहिताः सञ्जाताः आसन्। अल्पे वयसि एव बह्वीषु गोष्ठीषु
यत्र बहवः ख्यातिलब्धाः विद्वांसश्चासार आसन् तत्रापि सः आध्यक्ष्यमपि निरूढवान्। बहुषु काव्य सम्मेलनेषु काव्यपाठेन सह जनेभ्यः आनन्दं वितरितवान्। भारतस्य विविधाः संस्थाः आचार्यं विविध पुरस्कारेण पुरस्कृतवन्तः। तेषु केचन उल्लेखनीयाः यथा हिमाचल सर्वकारेण संस्कृत हिंदी लेखक सम्मानं दत्तम्, भारत सर्वकारेण श्रेष्ठतम अध्यापक सम्मानं दत्तम्, हिमोत्कर्ष राष्ट्रीय संस्था द्वारा संस्कृत संस्कृति सेवा पुरस्कारः इत्याद्यः बहवः पुरस्काराः सन्ति। येषां तस्य पार्श्वे उल्लेखाः अत्र न कर्तुं शक्यन्ते। आचार्यस्य एव प्रयत्नेन संस्कृत दिवसस्य आयोजनं सम्पूर्णे भारते क्रियते। आचार्य एव भारत सर्वकार समक्षम् एनं प्रस्तावं प्रस्तावितवान्। सर्वकारेणापि सहर्षम् एतत् स्वीकृतं यत् निश्चयेन सम्पूर्णे भारते संस्कृत दिवसः भवेदेव। आचार्य दिवाकर दत्तेन बहवः ग्रन्थाः अपि लिखिताः। तस्य तथा सहस्र शीर्षा सूक्तम् अस्य हिंदी व्याख्या तेन लिखिता, शांति सुखोपसोपानम हिंदी भाषायां, विचारामृत हिंदी भाषायां, महापुरुष वचनायां संस्कृत काव्यम, गांधी वचनामृतम संस्कृत काव्यम, वेदांत प्रश्नोत्तरमाला मधुरिमा संस्कृत काव्यम, फलादेश कल्पतरु ज्योतिष काव्यम इत्यादि काव्यम विरच्य संस्कृत सेवां च सः बहुध्यानेन सुष्ठुरीत्या प्रतिपादितवान्। पत्रकारितायामपि आचार्यस्य विशेष रुचिः आसीत्। अस्मिन् क्रमे विश्व शांति नामकस्य साप्ताहिकस्य संचालनं कृतं। पुनः दिव्य ज्योतिः नामिका संस्कृत मासिक पत्रिका प्रारब्धा। एषा पत्रिका 1956 तः इदानीं यावत् प्रवाहमाना वर्ते। अस्याः पत्रिकायाः एव ग्रहणं संस्कृत अकादमी द्वारा कृतमस्ति। अस्मिन्नेव क्रमे लोकबन्धुः पुनः अमर हिमाचल आदि पत्रिकाः अपि सम्पादिताः। अनुसन्धानेपि आचार्यस्य महती रुचिः आसीत्। शोधार्थं सः सर्वदा छात्रान् प्रेरितवान्। अत एव आचार्येण संस्कृत शोध संस्थानमपि संस्थापितम्। अस्मिन् संस्थाने बहुविधाः कार्यक्रमाः यथा संस्कृत कवि सम्मेलनं, शोध संगोष्ठी, विद्वद्गोष्ठी इत्यादयः आयोज्यन्ते स्म। मित्राणि, संस्कृत प्रचार प्रसाराय हिमाचल प्रदेशे एका संस्कृत विश्व परिषद नाम्ना संस्था अपि तेन संस्थापिता। अन्या संस्थया हिमाचल प्रदेशीय संस्कृत साहित्य सम्मेलनमपि आयोजितम्। 1972 तमे वर्षे हिमाचल प्रदेश कला संस्कृति भाषा अकादम्याः यदा स्थापना जाता तदा आचार्यः संस्थापक सदस्येन तत्र स्थितः आसीत्। एवमेव बहूनां संस्थानां सदस्यत्वेन बहुविधं कार्यं सम्पादितवान्। आकाशवाणी शिमला द्वारा तस्य बहुवारं कवितायाः भाषणस्य प्रसारणं च जातम्। हिमाचल प्रदेश विश्वविद्यालये संस्कृत विभाग स्थापना निमित्तं तस्य कृत प्रयासं सर्वे अद्यापि स्मरन्ति एव। हिमाचल प्रदेश शिक्षा विभागे OSD पद निमित्तं स एव प्रयत्नं कृतवान्। तस्य व्यक्तित्वं बहुआयाम युक्तम् आसीत्, भाषण कौशलं दिव्यमाकर्षकम् आसीत्। आचार्यः यत्र कुत्रापि संस्कृत व्याख्यानमालायां, संगोष्ठीषु, कवि सम्मेलनेषु धारा प्रवाहेण संस्कृतेन संभाषते स्म तदा जनाः आश्चर्यचकितं भूत्वा तस्य मुखमेव पश्यन्ति स्म। प्रत्यक्षदर्शिनः वदन्ति, अहं तु न दृष्टवान्, दर्शनं न कृतवान्, किन्तु प्रत्यक्षदर्शिनः वदन्ति यदा आचार्यः भाषमाणः आसीत् तदा रोमहर्षश्च जायते स्म। आचार्यः सर्वदा संस्कृतभाषी एव आसीत्, अतः समाजे तस्य किञ्चित् विशिष्टमेव स्थानम् इदानीमपि स्मरन्ति जनाः। आचार्य दिवाकर दत्तस्य विराट व्यक्तित्वं, सरल हृदयत्वं, शिष्य पोषणत्वं, काव्यकृतित्वं चाधिकृत्य तस्य शिष्य प्रवरेण राष्ट्रपति सम्मान भाजकेन आचार्य केशव शर्मणा दिवाकराचार्य चरितं नामकम् एकं महाकाव्यं लिखितम्। अनेन महाकाव्येन तस्य व्यक्तित्वं दिग्दिगन्तं प्रसारितम्। आचार्यस्य शिष्य परंपरापि दीर्घा दृश्यते। तस्यां शिष्य श्रृंखलायाम् आचार्य शालिग्राम महोदयः साति दिवंगतः। अनन्तरम् आचार्य केशव शर्मा मशोबरा, आचार्य केशव राम शर्मा सोलन इत्यादि बहवः प्रभूत संख्यायां शिष्याः संस्कृत सेवारताः इदानीमपि दृश्यन्ते। एवं क्रमेण शिष्योत्पादन द्वारा आचार्यः सर्वदा संस्कृत समाजे जीवति। अद्य विद्वल्ललाट भूतस्य आचार्य दिवाकर दत्तस्य जन्मदिनमस्ति। अतः तं संस्कृत ध्वजवाहकं परम विद्वांसं पुनः पुनः
स्वप्रणामाञ्जलिं समर्पयामि। अकादमी जनेभ्यः आभारं प्रस्तौमि यत् महतां विदुषां जयन्ती महोत्सवम् आयोजितवन्तः तथा च तेषां विषये चर्चितुं मह्यम् अवसरं दत्तवन्तः। वस्तुतः तस्य यत् काव्यं तस्य यत् जीवनमस्ति तत् सर्वम् अस्माभिः अध्ययनीयमेव, यावत् शक्यं जीवने आचरणीयमेव। अन्यथा एतादृशः जनः कुत्र गमिष्यन्ति इति तु न जाने, किन्तु अस्माकम् उपरि अङ्गुलिः निश्चयेन अग्रिमा या पीढ़ी आगमिष्यति सा तर्जयिष्यति। अतः दिवाकर दत्त महाभागानां यत् किमपि कृतित्वम् अस्ति तस्य अध्ययनं कृत्वा तत् स्वजीवने आचरितव्यम् इत्येव विनिवेद्य वाणीं विरमामि। भवतां सर्वेषां हार्दिकं धन्यवादं वितीर्य विश्वनामं स्वीकरोमि। जयतु संस्कृतं, जयतु भारतम्। मनोज जी। धन्यवाद महोदय। वस्तुतः विद्या विनियोपेतः सिद्धान्तः आचार्याणां तेषां सिद्धान्तानाम् अनुकरणम् आवश्यकम्। यतोहि विद्युता मधुरयोः कस्तूरी चन्दनयोः सङ्गमः तेषु आसीत्। निश्चयेन तेषां यत् कृतित्वम् अस्ति तत् अनिर्वचनीयम् अस्ति। तेषां कृतित्वं व्यक्तित्वं च दिवाकरमेव, दिवाकराचार्यवर्याणां व्यक्तित्वं सर्वदा संस्कृत जगतः प्रकाशनं करिष्यति इति न संशयः। निश्चयेन तेषां विषये यत् किमपि वदामः तद् न्यूनम्, अस्माकं तु तद् किमपि वक्तुं न शक्यते। तथापि तेषां स्मरणम् अस्माभिः क्रियते। तथा च तेषां याः रचनाः सन्ति तासां रचनानां यदि एकम् अंशम् अपि वयं पठामः तर्हि अस्माकं जीवने नवीना ऊर्जा प्राप्यते। यतोहि दिव्यज्योति विश्वशान्ति पत्रकारितायां महोदयस्य बहु ख्याति अस्ति और दिव्यज्योति कारणतः अखिले विश्वे महोदयस्य योगदानं तथा च महोदयस्य सुख्यातिः प्राप्यते। सम्प्रति अस्माकं देवभूमि हिमाचले ऋषीणां महत् योगदानम् अस्ति। वैदिक ऋषयः अत्र हिमाचले तपम् आचरितवन्तः। अतः वेदेषु ऋषिकाणां योगदानम् इति विषयमधिकृत्य अहं साक्षात् निवेदयामि। डॉक्टर अनिता भार्गव महोदयः सन्ति। महोदयः वेदेषु ऋषिकाणां योगदानम् इति विषयं प्रतिपादयन्ति। महोदयः। हरि ओम, सर्वेभ्यो नमो नमः। सर्वप्रथमं मम पक्षतः आचार्य दिवाकर दत्त महोदयानां कृते श्रद्धाञ्जलयः। अहम् अपि पुनः पुनः तेषां स्मरणं करोमि, यतोहि यस्मिन् महाविद्यालये अहं पाठयामि तस्य उद्घाटनं आचार्य महोदयानां शिष्येन शास्त्री परमानंद महोदयेन कृतः। अहं पुनः पुनः स्मरणं करोमि महोदयानां। तर्हि अद्य अस्मिन् जयन्ती अवसरे तेषां महोदयानां मम व्याख्यानस्य विषयः अस्ति वेदेषु ऋषिकाणां योगदानम्। अद्यत्वे महिला पुरुषवत् शिक्षा, चिकित्सा, राजनीति, ज्ञान विज्ञान, योग, अध्यात्म, सेना, संगीत, क्रीडा, लेखन, पत्रकारिता, प्रशासन आदिषु भिन्न भिन्न क्षेत्रेषु समाज सेवायाः, राष्ट्र सेवायाः कार्येषु संलग्नाः सन्ति। कुत्रचित् सा प्रधानमंत्री पदे आसीना, कुत्रचित् देशस्य सर्वोच्च पदे प्रथम नागरिक रूपेण राष्ट्रपति पदेन आरूढ़ा। साम्प्रतमेव महिलाएषु भिन्न भिन्न क्षेत्रेषु कार्यं कुर्वन्ति, भागं निर्वहन्ति एवं नास्ति। प्रायः बहुनां चिन्तनम् अस्ति यत् प्राचीन काले नारीणां स्थितिः तथा न आसीत् यथा अद्यत्वे। महिला केवलं गृहे स्थित्वा गृहकर्माणि एव करोति स्म। तस्य स्थितिः समाजे सम्यक् न आसीत्। महिलानां कृते तथाविधा अधिकाराः न आसन् यथा पुरुषाणां कृते। परन्तु एतत् सर्वदा असत्यम्। एषस्तु भ्रम एव। स्त्री पुरुषेषु तदा कोऽपि भेदो न आसीत्।
महिला पुरुषेभ्यो न्यूना न आसन्, सर्वेषु क्षेत्रेषु सा अधिकार प्राप्ता आसन्। एतद् अर्थम् अस्माभिः संस्कृत साहित्यस्य अवलोकनं करणीयम्। संस्कृत साहित्यं द्विविधम् अस्ति, लौकिकं वैदिकं च। वैदिक साहित्यस्य अध्ययनेन ज्ञायते यत् वैदिक काले स्त्रियः अपि मन्त्रद्रष्ट्र्यः आसन्, या ब्रह्मवादिन्यः ऋषिकाश्च उच्यन्ते। एता ऋषिका अनेक मंत्राणां साक्षात्कारं कृतवत्यः, ये मानव जीवनोपयोगिनः सन्ति। वैदिक काले नारीणां महत्वपूर्णं गौरवपूर्णं च स्थानम् आसीत्। सा माता, भगिनी, पुत्री, पत्नी रूपेण च सर्वथा आदरणीया आसीत्। वैदिक काले द्वे प्रकार के स्त्रियोः वर्णं समुपलभ्यते, ब्रह्मवादिनी, सद्योद्वाहा च। या स्त्रियः ब्रह्मचर्याश्रमा अनन्तरं गृहस्थ आश्रमे प्रवेशं कृत्वा तस्य नियमान् पालयित्वा मातृत्वपदं गौरवान्वितं कुर्वन्ति स्म, ताः सद्योद्वाहा उच्यन्ते स्म। या स्त्रियः ब्रह्मचिन्तने, ब्रह्मविषयक व्याख्याने च स्वतपःपूतं जीवनं यापयन्ति स्म, ताः ब्रह्मवादिन्यः उच्यन्ते स्म। अध्यात्म जीवने रहस्यपूर्ण समस्यानां समाधानं स्वतपसा वैदुष्येन च तासां कृते सरलं कार्यम् आसीत्। ब्रह्म तत्व ज्ञान परिपूर्णा तामा दार्शनिकैः शास्त्रार्थं कर्तुमपि सक्षमाः। तत्वज्ञानी याज्ञवल्क्यः यदा स्वपत्न्योर्मध्ये सम्पत्ति विभाजनं कृतवान् तदा ब्रह्मचारिणी मैत्रेयी स्वपतिम् अपृच्छत्, येन अहम् अमृतानास्यां किं कुर्यामि इति। एतादृशाः ब्रह्मवादिन्यः स्त्रियः वेदमन्त्राणां साक्षात्कारं कृतवत्यः, या ऋषिका कथ्यन्ते। वैदिक इतिहासे अनेकाः ऋषिकाः बभूवुः, तासु काश्चन प्रमुखाः सन्ति। अदिति, ऋग्वेद संहितायाम् अदितेः सर्वाधिका चर्चा प्राप्यते। मंत्रदृष्टिषु नारीषु अदिति एकाकिनी एतादृशी नारी अस्ति, यस्याः नाम्नः उल्लेखः ऋग्वेदे 90 वारं समुपलभ्यते। अदिति मंत्रद्रष्टे नारी अस्ति, या स्वतपोबलेन ऋग्वेदस्य 10 मण्डलस्य 270 सूक्तस्य 9 मंत्राणां साक्षात्कारं कृतवती। सूक्तेऽस्मिन् अदिति इति नाम्नः उल्लेखो प्राप्यते, अतः एषां मंत्राणां दृष्टिः स्वयमेव अदिति इत्यत्र न सन्देहावसरः। अदिति द्वारा दृष्ट ऋग्वेदस्य 4th मण्डलस्य 18 सूक्तस्य मंत्रैः इंद्रेण वृत्रासुरस्य अनवलषित कार्यप्रणाल्या प्रशंसनीय प्रभावो दृश्यते। इंद्रेण जन कल्याण हेतु वृत्र नामधेय दैत्य द्वारा अवरोधित नद्यः प्रवाहिता, जनद्वेषी वृत्रासुरस्य वधं कृतं च। 10 मण्डलस्य 270तमे सूक्ते देवानां उत्पत्ति वर्णनं तथा सप्तपुत्रैः सह द्विलोकगमनस्य चर्चा अस्ति। अदिति महर्षि कश्यपस्य पत्नी तथा देवानां माता अस्ति। महर्षेः तत्कालीन सामाजिक प्रथानुसारं 2 पत्न्यौ स्तः। द्वितीया पत्न्याः नाम दिति आसीत्। दितेः गर्भात् दैत्याः समुत्पन्नः तथा अदितेः गर्भात् आदित्याः देवाः समुत्पन्नः। देवासुर संग्रामस्य सूत्रधात्री इयम् अदितिरेव। दैत्याः स्वपरुषेण स्वर्गात् देवान् बहिर्कृत्य अमरावतीम् अधिकृतवन्तः। ईदृशीं स्थितिं दृष्ट्वा पुत्राणां सा शोकाकुला जाता। सा स्वपतिं कश्यपं पृष्टवती, क्लेश विमोचन हेतु अहं किं करवाणि। कश्यप ऋषि उक्तवान् यत् विष्णु आराधनं कुरु। विष्णो कृपया तपसा च सा वरम् उपलब्धवती। तत्र भगवान् विष्णु तस्यै उक्तवान् यत् स तस्य गर्भे प्रविष्टो भविष्यति। एवमेव जातम्। स वामन रूपधारी रूपेण तत्र आगतः इति कथां वयं सर्वे जानीमः। एवमपि उच्यते यत्
एकदा ऋषि वामदेवः स्वमात्रं तिरस्कृतवान्। तस्य माता अदिते पार्श्वे आगतवती। नारीणाम् अपमानम् असोढुम् असमर्था अदिति ऋग्वेदस्य 4th मण्डलस्य 18तमे सूक्ते मन्त्रमाध्यमेन वामदेवं तिरस्कृत्य वदति, भो विज्ञ, एताः जलवत्याः नद्याः हर्षसूचकं कलकल शब्दं कृत्वा गच्छन्ति एव। हे ऋषे, ताः पृच्छन्तु किं वक्तुम् इच्छन्ति। अदितेराशयं स्पष्टमस्ति। समाजे राष्ट्रे च यो जनः उत्पीडनं करोति स वृत्रासुरवत् दण्डनीयो भवति। वृत्रासुरः नदीनाम् अवरोधं कृत्वा पापं कृतवान्। भवान् अपि स्वादरणीयां पूजनीयां मात्रं कष्टं दत्त्वा समाजस्य सन्मार्गं दूषितं कृतवान्, अतः भवान् अपि दण्डनीयः। द्वितीया अस्ति सूर्या। सूर्यस्य पुत्री सूर्या अपि ऋषिका आसीत्। एषा ऋग्वेदस्य 10 मण्डलस्य 85 सूक्तस्य 47 मन्त्राणां द्रष्टृ। ब्रह्मवादिनी सूर्या स्वादृष्ट ऋग्संहिता सूक्तेषु विवाह संबंधी सुंदरम विशदम च वर्णनम यथा कृतवती तस्या उदाहरणं यदि अन्यत्र संभवं नास्ति परंतु दुर्लभम अवश्यम अस्ति इति वक्तुं शक्यते। आदौ मंत्रेषु चंद्रेण सह सूर्यायाः विवाह वर्णनम् अस्ति। येषां मंत्राणाम् आध्यात्मिक आदि दैविक आदि भौतिक अर्थाश्च भवन्ति। सूर्यायाः उत्तमोत्तम आदेशाः उपदेशाः स्त्रीणां कृते प्रेरणा स्रोतांसि सन्ति। ये तत्कालीन नारी संबंधिनी सामाजिक स्थितिं सम्यक् प्रदर्शयन्ति। विवाह काले विवाह परिपक्वावस्थायां भवति तस्मिन् काले, अर्थात् बाल विवाहस्य प्रथा न आसीत्। विवाहानन्तरं कन्यायाः गोत्र परिवर्तनम् अपि भवति स्म। एतद् वयम् अद्यापि पश्यामः। नारी गृहस्य शासिका मन्यते स्म। वृद्धत्वं यावत् स्वपत्युः प्रीतिभाजनं भूत्वा तस्मै शासनाय उक्तम्, इह प्रिय प्रजाया ते समृद्धताम् अस्मिन् गृहे गार्हपत्याय जागृहे। अन्यत्र एवमपि उक्तम्, गृह्णामि सौभाग्यत्वाय हस्तं मया पत्न्या जरदष्टिर् यथा सह। सम्राज्ञी श्वशुरे भव सम्राज्ञी श्वश्रुवा भव नान्द्री सम्राज्ञी भव सम्राज्ञी अतिदेवृषु। यदि इदानीम् अस्माकं बालिकाः ईदृशम् आचरेयुः तदा अस्माकं परिवाराः स्वर्गवत् भविष्यन्ति इति मम विचारः। तृतीया अस्ति अपाला। ऋक्संहितायाः 8 मण्डलस्य 91 सूक्तस्य दृष्टिः ब्रह्मवादिनी अपाला अस्ति। स्वतपश्चर्यया अपालां सुपालां कुर्वती इयं कन्या उपर्युक्त सूक्तस्य 7 मन्त्राणां साक्षात्कारं कृतवती। अस्य पुष्टि 7 मन्त्रेण भवति। अस्मिन् मन्त्रदृष्टिः स्वनामोच्चारणेन सह इंद्र स्तुतिं कुर्वती कृतज्ञतां ज्ञापयति। अपालाम् इंद्र त्रिष्पुष्यति कृणोः सूर्यत्वम्। महर्षे अत्रेः आश्रमः सन्ततेर अभावे शून्यम् आसीत्। दम्पत्तेः बलवती इच्छा आसीत् यत् पुत्र्याः वा जन्म भवेत्। किञ्चित् कालानन्तरं गृहे पुत्र्याः जन्म जातम्। कथ्यते यत् अपाला त्वक् दोषेण ग्रस्ता आसीत्। एतत् कारणात् ऋषि दम्पती बहु दुःखितः आसीत्। एतत् कृते ऋषि बहु प्रयत्नः कृतवान् परन्तु असफलः जातः। अपालायाः पति कृशाश्व अपि बहु प्रयत्नः कृतवान् त्वक् दोष निवारणाय परन्तु सः अपि असफलः जातः। परन्तु अपाला स्वयमेव इन्द्रस्य स्वयमेव स्तुतिं कृतवती तथा त्वक् दोषात् निवृत्ता जाता। एवमपि उच्यते उक्तम् आसीत् शास्त्रेषु यथा कृशाश्व यास्तु अपालायाः पति आसीत् तेन कृशाश्व ऋषिणा तस्य परित्यागः कृतः। सा खिन्न मनसा पितृगृहे एव तिष्ठति स्म। ब्रह्मवादिनी अपाला इन्द्रस्य स्तुतिं कृतवती। इन्द्रम् आहूय सोमपानम् अपि कारितवती। तेन इन्द्रः प्रसन्नो भूत्वा वराय
अकथयत् सा प्रार्थितवती इन्द्रदेव पूर्वं मम पितुः शिरसि केशाः भवन्तु तदनन्तरं मम त्वक् दोषं दूरीकुरु। इत्थं ज्ञानं भवति यत् पूर्वप्राचीनकाले कन्यायाः पितृकुलेन सह पितृकुलस्य कथम् आदरं करोति स्म, तस्या मनसि पितृकुलस्य कृते कथम् आदरः आसीत्। तर्हि अत्र अस्य त्वक् दोष निवारणस्य पृष्ठे तत्कालिक समस्या सामाजिक समस्यायाः संकेतः निहितो अस्ति। यस् सर्वगुण संपन्नां साध्वीम् अपालां दुखी करोति। पतिकृशास्य व्यवहारं दृष्ट्वा अपालायाः हृदय विद्रोहं करोति, आन्दोलयति। सा दुसाध्य त्वक् दोष निवारणाय तत्परा भवति। अपालायाः स्वतंत्र साधनया सिद्ध्यति यत् वैदिक संहिता कालीन नार्यः पुरुषस्य पौरुषत्वम् आह्वयन्ति स्म। सबला नारी एव तपसा त्यागेन बलिदानेन च न केवलं नरमेव अपितु नारायणमपि नन्तुं समर्था। कन्यायाः पितृकुलं प्रति बहु आदरः आसीत्। यदा इन्द्रः वराय कथयत् तदा सा पूर्वं स्वपितुः कृते वरम् अयाचत्। एवं अग्रे अस्ति लोपामुद्रा। ऋषिका लोपामुद्रा महर्षि अगस्त्यस्य धर्मपत्नी आसीत्। एषा संयम तप एवं पातिव्रत्यार्थं विश्वविख्याता। ऋक्संहितायाः प्रथममण्डलस्य शतोत्तर नवशततिः सूक्तस्य दृष्टि लोपामुद्रा तृतीयमन्त्रे संहिताकालीन नारीणाम् अधिकाराणां कर्तव्याणां च पुरुषवत् समरूपेण वर्णनं कृतवती तथा गृहस्थधर्मस्य निर्वाहं प्रति संकेतितवती। अनया दृष्टसूक्तस्य वर्ण्यविषयेन सुस्पष्टं भवति यत् तत्कालीन दम्पतेः जीवनम् आनन्दमयम् आसीत्, यतोहि पाणिग्रहण संस्कारस्य व्यवस्था यौवन परिपक्व अवस्थायामेव संपन्ना भवति स्म। जीवनं समृद्धि संयम विद्यार्जन परा आसीत्। तस्मिन् काले वैवाहिक जाति बन्धनमपि न आसीत्। राज्ये लोपामुद्रा महर्षि अगस्त्ययोः प्रणयबन्धनम् अस्य प्रमाणम्। देशभक्त्याः गुणैरलङ्कृता एका एव सन्ततिः श्रेष्ठा इति विचारशीला लोपामुद्रा स्वपतिं वदति सहस्र मूर्खपुत्राणाम् अपेक्षया एका एव देशभक्तः समाजसेवकः चरित्रवान् विद्वान् पुत्रः श्रेष्ठः। इदानीम् अग्रे अस्ति रोमशा। अहं संक्षिप्तरूपेण वदामि यत्र समयाभावात्। ब्रह्मवादिनी रोमशा द्वारा दृष्ट ऋक्संहिता सूक्ते नारीणां गौरवस्य चर्चायाः उपदिष्टाः मन्त्राः सन्ति। यथा उपोपमे परामृश मामे दभ्राणि मन्यथा सर्वाहमस्मि रोमशा गान्धारिणी इव आविका। रोमशा बृहस्पतेः पुत्री तथा भावयज्ञस्य पत्नी आसीत् इति मन्यते। कथ्यते यत् यस्याः शरीरे रोमावली आसीत्, यस्मात् अस्य विवाहे बाधा अपि आसीत्। नारी समाजे बुद्धि विकासाय एषा उपदिष्टवती। यही उपायै नारीणां बुद्धि विकासो भवेत् तेषां प्रसारं कृतवती एषा। रोमशा शब्दस्य सार्थकता विषये अपि उक्तम्। अस्याः प्रत्येकस्मिन् लोमने शास्त्रीय ज्ञानम् आसीत्, अतः एषा रोमशा उच्यते। एषा सर्वदा धर्म नीति बुद्धि वृद्धि उपायानां प्रचारं कृतवती। एषा ऋक्संहितायाः शतोत्तर षड्विंशति सूक्तस्य सप्तमन्त्राणां साक्षात्कारं कृतवती। अस्मिन् सूक्ते उद्योगिनं पुरुषं प्रति कृतज्ञताज्ञापनम् अस्ति, यतोहि स बुद्ध्या कार्यं करोति। बुद्धि माध्यमेन वयं साफल्यं प्राप्नुमः। अस्माकं साफल्ये बुद्धेः दृढतायाः बहु सहयोगो भवति। यः मानवः बुद्धिं दृढतया सह स्वीकरोति तस्य सर्वदोषान् दूरीकृत्य बुद्धिरपि तस्य सहयोगं पत्नीवत् करोति। उद्योगिनं पुरुषं बुद्धि स्पष्ट रूपेण वदति, एवं मा चिन्तयतु यत् मम पार्श्वे विद्यारूपी धनं न्यूनम् अस्ति, यतोहि अहं सर्वधन संपन्ना अस्मि। अत्र संकेतः अस्ति यत् केनापि प्रकारेण नारी पुरुषात् न्यूना नास्ति, सर्वाहम् अस्मि इति शब्दे महती शक्तिरस्ति। यमि वैवस्वति। ऋग्वेदस्य दशम मण्डलस्य दशम सूक्तस्य दृष्टिः अस्ति यमि वैवस्वति।
अस्मिन् सूक्ते 14 मन्त्राः सन्ति येषु यमी द्वारा सहोदरेण यमेन सह पाणिग्रहणस्य प्रार्थना कृता अस्ति। ईदृशं प्रस्तावम् अनैतिकं सामाजिक परंपरा विरुद्धं मत्वा यमः न स्वीकरोति। संवाद रूपेण सूक्तस्य वर्णनं कौतूहलपूर्णम् अस्ति। काम वासना अभिभूता यमी सहोदरेण सह अनैतिक संबंध स्थापनाया बहुतर्कं करोति। सांसारिक प्रलोभने स भ्रातरम् आकर्षितुम् इच्छति। सा चक्रारी समाजे कार्यकरणाभिलाषया स्वभ्रातुः समक्षम् आत्मसमर्पणं करोति। वदति किं तेन भ्रात्रा ये यस्य उपस्थितौ भगिनी दुखिता भवेत्, तथा च किं तेन भगिन्या यस्य जीवितेन भगिनी दुखिता भवेत्। चरित्रवाणी यमः स्वौदात्त चरित्रेण असामाजिक विचारान् अस्वीकरोति। यमः स्वभगिनीं स्पष्ट रूपेण वदति पाणिग्रहणम् अस्माकम् अभीष्टं नास्ति। प्रजापतिना एव आवियोर उत्पत्ति एकस्याः मातुर उदरात् कृता इति संबंधं सर्वे देवाः जानन्ति। अतः विधात्रा स्थापित संबंधं कोऽपि त्रोटितुं न शक्नोति। यमी तव स्पर्शाद् अपि दूरं स्थातुम् इच्छामि, अतः शीघ्रमेव इतः गच्छतु, अस्मिन्नेव भवत्याः कल्याणम् अस्ति। एषः सूक्तो अद्यतनीय स्वेच्छाचारिणां युवयुवतीनां कृते अयं सूक्तः अत्यंत शिक्षाप्रदः। व्यक्तिगत जीवनात् सामाजिक जीवनस्य बहु महत्त्वम् अस्ति। यो जनः सामाजिक परंपराणां निर्वहनं न करोति, पशुवध आचरति, स स्वयमेव सभ्यजनेषु तिरस्कार भाजनं भवति। अग्रे अस्ति घोषा। वैदिक मंत्राणां साक्षात्कारं कुर्वती घोषा वैदिक परंपरया एव ज्ञानं प्राप्तवती। वैदिक संहिता युगे वेद प्रचारिका ब्रह्मचारिणी कन्या एव घोषा इति नाम्ना अधिकारिणी आसीत्। एषा कुक्षिवान् महर्षेः पुत्री आसीत्। वैदिक संहिता युगे नारी समाजस्य आधारः। कन्यायाः सामाजिक समस्यानां यथा सजीव चित्रणं संहिता संदेशवाहिका ब्रह्मवादिनी ब्रह्मचारिणी घोषा ऋग्वेदस्य 10 मण्डलस्य 39तः 40 सूक्ते कृतवती, तथा वर्णनम् अन्यत्र दुर्लभं वक्तुं शक्यते। सूक्तस्य अध्ययनात् ज्ञायते यत् तस्मिन् काले पुत्र्याः शिक्षा दीक्षापि पुत्रवत् एव आसीत्। पुत्रवत् अपि तस्याः लालनं पालनम् अभूत्। पितृवत् पितृभ्य दीर्घश्रवा अपि तस्यां बहु स्नेहति स्म। वैदिक वाङ्मयस्य अधिकारिणी वक्त्री घोषा स्वप्रौढ पाण्डित्याय सर्वत्र विख्याता। स्वशरीरस्य श्वेतकुष्ठ कारणात् पाणि ग्रहणाय उपेक्षिता अपि आसीत्। वैदिक काले कन्यानां कृते स्वतंत्रता पूर्वकं साधनायाः अधिकारः आसीत्, येन घोषा अश्विनी कुमार्योः प्रसन्नीकृत्य सुवर्णमयं शरीरेण सह देवतुल्यं पतिमपि प्राप्तवती। घोषायाः सूक्तेषु सत्यं शिवं सुन्दरम् इत्यस्य समन्वयः अस्ति। अस्याः मातृभाषा प्रेम स्पष्टयति। यथा सा वदति, अहं राजकन्या घोषा वेद संदेशवाहिका स्तुति पाठिका अस्मि। अग्रे अस्ति जुहु। मंत्र दृष्टिसु नारीषु जुहु ऋषिकाया नाम सादरं स्वीक्रियते। एषा ऋक् संहितायाः 10 मण्डलस्य 109 सूक्तस्य साक्षात्कारं कृतवती। ब्रह्मजाया नाम्ना व्याख्यातायाः अस्याः जीवनभृतेन ज्ञायते यत् तत्कालीन समाजे स्त्री परित्यागस्य प्रथा आसीत्। पंचमे मंत्रे स्वनामोच्चारणम् अपि करोति, यस्मिन् स्वपत्नी परित्याग कुर्वतः बृहस्पतेः ब्रह्मचर्य पालनस्य उल्लेखो अपि अस्ति। अग्रिम मंत्राभ्यां प्रमाणी भवति यत् तस्मिन् काले समाजे नारीणां बहु आदरः आसीत्। नारीषु पातिव्रत्य प्रभावेण महतीं शक्तिमपि स्वानुकूलयितुम् अदम्य साहसः आसीत्। अनेन एव कारणेन यदा बृहस्पति प्रमादवशात्
स्वपत्न्याः जुहुः इत्यस्याः परित्यागं करोति तदा नारी हृदया जुहुः स्व मार्गात् विचलिता न जाता यतो हि तस्य दृढ़ विश्वासः आसीत् यत् धर्मपरायणः सच्चरित्रः निर्णायकमण्डलः तस्य पक्षे एव निर्णयं दास्यति। देवानाम् आदेशैः पत्नी त्यागकृते प्रायश्चित्तं कुर्वन् बृहस्पति पुनः स्वपत्नीं स्वीकृतवान्। जुहुः द्वारा दृष्ट उक्तानुसारं संहिता कालस्य नारी अन्यायस्य प्रतिकाराय निर्णायक मण्डलस्य पार्श्वे गन्तुं समर्था आसीत्। निर्णायक मण्डलस्य निष्पक्षता एव तस्य वैशिष्ट्यम् आसीत्। तस्य पालनं सः सर्वदा करोति स्म। निर्दोष नार्याः परित्यागः तस्मिन् काले निकृष्टं कार्यम् आसीत् यस्य कृते परित्याग कर्तुः प्रायश्चित्तम् आवश्यकम् आसीत्। पतिव्रता नार्याः सहायता देवाः अपि कुर्वन्ति स्म अतः पातिव्रत्यस्य बहु महिमा आसीत् तस्मिन् काले। तत्कालीन नारी निर्भीका आसीत्। महोदय हाँ किंचित समयस्य यथा जुहुः द्वारा उक्त मंत्रेण यथा सा बृहस्पतिं वदति निर्भीका आसीत् एतस्य कृते भीमाजाया ब्राह्मणस्य उपनीता दुर्धां ददति परमेभ्यम् अर्थात् तपोबलेन यदा कदा निम्न स्तरस्य मानवो अपि उच्च स्तरं प्राप्नोति। इदानीं यद्यपि बहवः सन्ति मंत्र ऋषिका बहव्यः सन्ति यथा इंद्रमात्रः सार्परागी विश्वभारा शाश्वती दक्षिणा शर्मा इत्यादि बहवः सन्ति किन्तु समयाभावेन इदानीम् अहं स्वविषयं समापयामि। परवर्ती नारीषु प्रभावः आसां ऋषिकानां मंत्रदृष्टि अपाला लोपामुद्रा रोमशादि नारीणां प्रभावेणेव परवर्ती सुलभा नाम्नी कन्या दर्शन शास्त्रे महामुनि कपिलस्य माता देवहूति सांख्य शास्त्रे गार्गी मैत्रेयी च आध्यात्मिक क्षेत्रे मदालसा ब्रह्म विद्यायां विदुला राजनीतिक क्षेत्रे ख्यातिं प्राप्तवत्यः। वयम् उभयभारतीमपि न विस्मर्तुं प्रभवामः। मण्डनमिश्रस्य धर्मपत्नी स्ववैदुष्येन भगवान् शङ्कराचार्यमपि मौनं कारयितवती। धन्या एतादृश्याः स्त्रियः यासु वयमपि अद्य गौरवम् अनुभवामः। अद्यत्वे संकीर्णवादिनः जनाः किमपि वदेयुः परन्तु एतत् कटु सत्यमस्ति यत् वैदिक संहिता काले नारी जीवनस्य प्रत्येकस्मिन् क्षेत्रे पुरुषवत् अधिकार प्राप्ता आसीत्। जयतु संस्कृतं जयतु भारतम्। धन्यवादः। धन्यवाद महोदय। यथा अद्यत्वे स्त्रियः सेनायां सन्ति, अंतरिक्ष लोके अपि गताः सन्ति, तथा च विविधेषु कार्यक्रमेषु अग्रगण्याः सन्ति। तथैव साक्षात्कृत धर्माणाः ऋषयमुनयश्च बहवो तु तेषु ऋषिषु ऋषिकाः अपि आसन्। यही मंत्राणां दर्शनं कृतं। तेषु प्रायशः ऋग्वेदे 24 ऋषिकाणां वर्णनं प्राप्यते, सामवेदे यजुर्वेदे 23 ऋषिकाणां वर्णनं प्राप्यते। यतो हि ऋषिकाभ्यः वेदाः एव न पाठिता अपितु ऋषि निर्माणे अपि योगदानं कृतं। कथं ऋषीणां निर्माणं करणीयम् एतत् कथं शक्यम् अभवत्? यतो हि ईश्वरेण वेदेषु स्त्रीभ्यः पुरुष सदृशं वेद पाठनस्य भावः प्रकाशितः अस्ति। बहु सम्यक् प्रतिपादितं महोदय, हार्दिक धन्यवादः। सम्प्रति सर्वं संस्कृते जायमानम् अस्ति। संस्कृतमयं च व्यक्तित्वम् आचार्यवर्याणां, तर्हि संस्कृतं किमर्थम् आवश्यकम्? प्रायशः सर्वेषां ये अस्माभिः सह युक्ताः श्रोतारः सन्ति मनसि प्रश्नः एव भवति कि संस्कृतं किमर्थम् आवश्यकम्। तो एतदर्थम् एतद् विषयं प्रतिपादयितुम् अहं निवेदयामि श्रीमती अनुराधा महोदया संस्कृतं किमर्थम् आवश्यकम् इति मितं च सारं वचो हि वाग्मिता इति महोदया प्रतिपादिष्यति। संस्कृतं किमर्थम् आवश्यकम्? अनुराधा महोदय। सर्वेभ्यः नमस्कारः। अहम् अनुराधा अद्य भवतां समक्षे संस्कृतं किमर्थम् आवश्यकम् इति विषयम् आधारीकृत्य किञ्चित् वदामि। आधुनिककाले अपि संस्कृतं किमर्थम् आवश्यकम्, संस्कृतस्य का उपयोगिता वर्तते?
यदि मां कश्चन पृच्छति यत् किमर्थं संस्कृतम् आवश्यकं, तर्हि अहं तो इदमेव उत्तरामि यत् यथा जीवनार्थं जलम् अन्नम् आवश्यकं भवति, तथैव यथा जीवनार्थं जलम् अन्नं श्वसनम् आवश्यकं भवति, तथैव अस्माकं जीवनार्थम् अस्माकं भारतीयानां कृते संस्कृतमपि अत्यावश्यकं भवति। इदानीं मया केचन अंशाः प्रस्तूयन्ते येन स्पष्टं भविष्यति यत् इदानीमपि संस्कृतस्य का आवश्यकता वर्तते। सर्वप्रथम सुदृढ राष्ट्र निर्माणाय राष्ट्रं मुख्यं भवति। यावत् यथा एकम् उदाहरणं ददामि, यावत् यथा एकं वृक्षः भवति, यावत् वृक्षस्य मूलं जीवति, जब तक वृक्ष की जड़ मजबूत है, सुदृढ़ भवति, सुरक्षितं भवति, तदा पर्यन्तं वृक्षः अपि सम्यक् सुदृढ़ः भवति। तथैव अस्माकं भारतीयानां मूलं संस्कृतम् अस्ति। यावत् पर्यन्तम् अस्माकं मूलं सुरक्षितम् अस्ति, तावत् पर्यन्तम् अस्माकं अस्मिता या अस्ति सा अपि सुरक्षिता अस्ति, तावत् पर्यन्तम् अस्माकं राष्ट्रमपि सुरक्षितं भवति। द्वितीयं, विश्व कल्याणार्थं संस्कृतम् आवश्यकम्। जगति स्फुटमिदं तथ्यं वर्तते यत् अस्माकं सम्पूर्णं संस्कृत साहित्यं यद् उपदिशति तेन न केवलं भारतीयानाम् अपितु सम्पूर्ण विश्वस्य कल्याणं सम्भवम् अस्ति। सम्पूर्ण विश्वस्य चिन्तनम् अस्माकं संस्कृतं करोति, न केवलं भारतीयानामेव। यथा अस्माकं संस्कृतम् अस्मान् उपदिशति, अयं निजः परो वेति गणना लघुचेतसाम् उदारचरिता नाम तु वसुदैव कुटुम्बकम्। अर्थात अस्माकं कुटुम्ब वसुधा एव अस्ति। वसुधा नाम पृथ्वी एव अस्माकं परिवारः अस्ति। यदा एवं यदि चिन्तनं भवति तर्हि किमर्थं वयम् अहितं चिन्तयामः कस्यचित्। इदानीमपि वर्तमान समये अपि यथा कोरोना कालः अस्ति, अन्ये देशाः अहितं चिन्तयन्ति, किन्तु अस्माकं देशः किं चिन्तयति, अन्येषां सुखमेव। यथा अस्माकं संस्कृतमपि अस्मान् उपदिशति, अस्माकं संस्कृतम् अस्माकं रक्ते अस्ति, अस्माकं संस्कृतम् अस्मान् सर्वदा उपदिशति। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। सर्वमंगल मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमस्तुते। अर्थात सर्वेषां कल्याणं भवेत्, न तु केवलं मम, न तु केवलं भारतस्य, अपि तु सम्पूर्ण विश्वस्य एव कल्याणं भवेत्। यदि तादृशं चिन्तनं भवति तर्हि एतद् अस्माकं सम्पूर्ण विश्वमेव अस्माकं परिवारः एवं चिन्तनं भवति, तर्हि समस्या कुत्रापि न भविष्यति। तदर्थम् एतादृशं चिन्तनार्थं संस्कृतम् अत्यावश्यकम्। वर्तमानकाले अपि यदि एतादृशं चिन्तनं भवति तर्हि बहु एतादृशं चिन्तनमेव आवश्यकम् अस्ति, बहु सम्यक् भविष्यति। अनन्तरं संस्कृतं भारतीय संस्कृते आत्मा वर्तते, संस्कृतमेव संस्कृते मूलं वर्तते। अस्माकं संस्कृतमेव अस्मान् शिक्षयति, मातृदेवो भव, पितृदेवो भव, आचार्य देवो भव। अर्थात अस्माकं माता पिता आचार्य देवतावत् भवन्ति। यदि संस्कृतं वयं पाठयामः पठिष्यामः तदा एव एतादृशाः गुणाः अस्मासु आगमिष्यन्ति। अस्माकं संस्कृतमेव अस्मान् शिक्षयति यत् राम आदिवत व्यवहर्तव्यम, अर्थात राम की तरह आचरण करो, न तो रावण आदिवत। रावण की तरह हमारा आचरण नहीं होना चाहिए, अपितु राम की तरह हमारा आचरण होना चाहिए। यदि अस्माकम् आचरणं रामवत करणीयमस्ति तर्हि तत् अस्माकं संस्कृत अध्ययनम् अत्यावश्यकम् अस्ति। महाविद्यालयेषु विद्यालयेषु संस्कृतं पाठनीयमेव, तदा एव अस्माकम् आचरणम् एतादृशं भविष्यति। चरित्र निर्माणार्थं संस्कृतम् आवश्यकम् अस्ति। मानवस्य नैतिक विकासः अनिवार्य। यदि वयं सुदृढ राष्ट्र निर्माणम् इच्छामः तर्हि अस्माकं नैतिक विकास चारित्रिक विकास अत्यावश्यकम् अस्ति। किन्तु कथं भविष्यति, कथं ज्ञानं भविष्यति, किं सम्यक् किम् असम्यक् अस्ति,
कथम् अस्माभिः आचरणं करणीयमस्ति, व्यवहारः अस्माकं कीदृशः भवेत्, तर्हि संस्कृतमेव अस्मान् पाठयति। मातृवत् परदारेषु परद्रव्येषु लोष्टवत् आत्मवत् सर्वभूतेषु यः पश्यति स पण्डितः। एतादृशम् आचरणं संस्कृतमेव अस्मान् शिक्षयति। वर्तमान समय वयं बहुधा पश्यामः, कलहः भवति, तर्हि वास्तविक धर्म ज्ञानाय संस्कृतम् आवश्यकम्। धार्मिक कारणात् कलहः जायमानाः सन्ति। मम धर्मः सम्यक्, मम धर्मः सम्यक् इति सर्वे जना वदन्ति, अनेके जना वदन्ति, किन्तु वास्तविक धर्म अस्ति किं? तद् ज्ञानमेव नास्ति। मम धर्ममेव सर्वोत्तमः अस्ति, मम धर्ममेव सर्वम् अस्ति, तद् किमर्थं वयं वदामः? यतोहि अस्माकं ज्ञानमेव नास्ति यत् किं सम्यक् अस्ति, सम्यक् धर्मः किम् अस्ति इति। तर्हि वास्तविक धर्म ज्ञानाय संस्कृतम् आवश्यकमस्ति, यतोहि संस्कृतशास्त्रेषु एव प्रतिपादितम् अस्ति यत् वास्तविकं धर्म किम् अस्ति इति। अनन्तरं समाजस्य धारणा परिवर्तनार्थं संस्कृतम् आवश्यकम्। केचन पाश्चात्य तथा च वर्तमान समये भारतीयाः अपि संस्कृतभाषां मृतभाषा इति वदन्ति, किन्तु ते न अवगच्छन्ति, ते न जानन्ति इयम् अमरभाषा, देववाणी, देवभाषा कथं वा मृतभाषा भवितुमर्हति। यतोहि संस्कृते एका उक्ति अस्ति, न वेति यो यस्य गुणप्रकर्षं सः तं सदैव निन्दति। यदि कश्चन कस्यचित् गुणं न पश्यति, गुणं तस्य एतद् गुणं वर्तते, तद् न जानन्ति, तर्हि स निन्दामेव करोति। स सम्यक् नास्ति, स सम्यक् नास्ति इति स सर्वदा निन्दामेव करोति, यतोहि तद् गुणमेव न जानन्ति। एतदर्थं ये संस्कृतं मृतभाषा इति वदन्ति, ते तु संस्कृतस्य गुणमेव न जानन्ति, तदर्थं तेषां निन्दां कुर्वन्ति। अतः अहं संक्षेपेणैव समापयामि। अन्ते एतदेव वदामि, संस्कृते संस्कृति ज्ञेया, संस्कृते सकला कला, संस्कृते सकलं ज्ञानं, संस्कृते किं न विद्यते। धन्योऽयं भारतदेशो, धन्या इयं सुरभारती, तदुपासका वयं धन्या, अहो धन्या परंपरा। जयतु संस्कृतं, जयतु भारतं, जयतु हिमाचलं। नमो नमः, धन्यवादः। बहु शोभनं महोदय। निश्चयेन जीवनं संस्कृतमयं कर्तुं, संस्कारमयं कर्तुं संस्कृतम् आवश्यकं। विश्वकल्याणाय, राष्ट्रीयतायै, चरित्र निर्माणाय, नैतिक विकासाय च संस्कृतम् आवश्यकम्। एतदेव यतोहि मनुर्भव इति प्रतिपादयितुं संस्कृतम् आवश्यकम्। यतोहि अद्यत्वे सामाजिक वातावरणं कीदृशमस्ति कि अस्माकं ये वृद्धाः, अस्माकं पूर्वजाः ये सन्ति, अग्रजकल्पाः, ते वदन्ति यत् आदमी बनो भाई, या आदमी की तरह रहो। तो आज के युग में ये कहना पड़ रहा है कि आदमी को कहना पड़ रहा है कि आदमी की तरह रहो, मतलब हम आदमी से, मनुष्य से नीचे चले गए। तो मनुर्भव इति प्रतिपादयितुं संस्कृतम् आवश्यकम्। तो संस्कृतम् आवश्यकम्। विद्यालयेषु संस्कृतं भवेत्, विद्यालयेषु संस्कृतमयं वातावरणं भवेत्। संस्कृतमयं वातावरणं विद्यालयेषु भविष्यति, तर्हि संस्कृतमयं राष्ट्रस्य निर्माणं भविष्यति। तो एतद् विषयं प्रतिपादयितुं विद्यालयेषु संस्कृत वातावरणम् अहं साक्षात् एव निवेदयामि। आशा महोदया बाल केन्द्रं संस्कृत भारत्या प्रकल्पः अस्ति, तस्य सह प्रान्त संयोजिका अस्ति। तु विद्यालयेषु संस्कृत वातावरणम् इति प्रतिपादितुम् अहं साक्षात् एव निवेदयामि। आशा महोदय, स्वागतम्। सर्वेभ्यो नमो नमः। सर्वप्रथमे दिवाकर महोदयाय अहं श्रद्धाञ्जलिम् अर्पयामि। सा विद्या या विमुक्तये। विद्या कथिता अस्ति या मुक्तिं ददाति। कस्मात् मुक्ति? प्रश्नः उत्पद्यते, कस्मात् मुक्तिः? तो मुक्ति दारिद्र्यात् मुक्ति, दोषात् मुक्ति, रोगात् मुक्तिः। परन्तु अस्य वास्तविक अर्थः वर्तते यत् शरीरस्य जन्म मरण बन्धनात् मुक्तिः विद्या एव भवति। विद्यायाः मुख्य लक्ष्यमेव वर्तते शरीरस्य मरण जन्म बन्धनात् मुक्तिः। तो वयं पूर्वमपि श्रुतवन्तः यत् विद्या ददाति विनयं, विनयं ददाति पात्रता, पात्रत्वात् धनम् आप्नोति, धनात् धर्मं, ततः सुखम्। अनेन प्रकारेण वयं विद्या सर्वं साधितुं शक्नुमः।
वयं विद्यायाः केन्द्रं तु विद्यालयः वर्तते। तो विद्यालयेषु छात्राः विभिन्न विषयान् पठन्ति। तेषु विषयेषु छात्राः संस्कृतविषयम् अपि पठन्ति। संस्कृतविषये छात्राः संस्कारान् पठन्ति, श्लोकान् पठन्ति। तो सर्वे जानन्ति एव छात्राः षष्ठी कक्षातः अष्टमी कक्षापर्यन्तं छात्राः इमं विषयम् अनिवार्यरूपेण पठन्ति। अनन्तरं नवमी कक्षातः द्वादश कक्षापर्यन्तम् इमं विषयं वैकल्पिकविषयरूपेण पठन्ति। तो इदानीं संस्कृत अध्यापकानां दायित्वं वर्तते विद्यालये संस्कृतवातावरणं निर्माणं करणीयं। तो कथं करणीयम् इति वयं चर्चयामः। एकं तु विद्यालये यदा संस्कृत अध्यापकः पाठयति, कक्षायां भवति, तदा सः संस्कृतेन पाठयति, सरलसंस्कृतेन पाठयति। हिंदी अनुवादः अपि करणीयं भवति, तदपि कुर्यात्। परञ्च तदा रिक्तकालः भवति, अनन्तरं वयं विषयं पाठयामः, अनन्तरम् अस्माकं पार्श्वे समयः भवति, तदा वयं वदामः छात्रान् भवान् पठतु, भवती पठतु, तदा वयं हिन्द्यां वदामः प्रायशः। तो वयं तत्र संस्कृतेन व्यवहारं कर्तुं शक्नुमः। यथा भवान् पठतु, हरि ओं भवती उत्तिष्ठतु, भवती पठतु। अनेन प्रकारेण अपि संस्कृतवातावरण निर्माणं भवति। तथा यदा षष्ठी कक्षायां छात्राः आगच्छन्ति, ते नूतनाः भवन्ति। तेषां मनसि संस्कृतरुचि उत्पादनाय अपि वयं किं कर्तुं शक्नुमः, अभिनयमाध्यमेन पाठितुं शक्नुमः। अभिनयमाध्यमेन कथं पाठनीयं भवति, यथा अध्यापकः अभिनयं करोति लेखनस्य, तदा छात्रः वदति लिखति। अध्यापिका अभिनयं करोति पठनस्य, तदा छात्रः साक्षात् वदन्ति पठति। लेखनस्य करोति तर्हि लिखति, उत्थानस्य अभिनयं करोति तर्हि उत्तिष्ठति, उपवेशनस्य अभिनयं करोति तर्हि छात्राः वदन्ति उपविशति। अनेन प्रकारेण छात्राः धातूनां ज्ञानम् अपि भवति। येन प्रकारेण अपि संस्कृत वातावरण निर्माणं भवति, छात्राः सक्रियाः भवन्ति। कक्षातः बहिः अपि संस्कृत अध्यापकस्य दायित्वं वर्तते। न केवलं कक्षायाम् एव संस्कृत वातावरण निर्माणं करणीयम्, अपि तु कक्षातः बहिः अपि संस्कृत वातावरण निर्माणं करणीयं। कथं कर्तुं शक्यते, यथा प्रातःकाले यदा अध्यापकः विद्यालयं प्रविशति, तदा सर्वे वदन्ति नमस्कार, परस्परं गुड मॉर्निंग वदन्ति। तदा वयं किं कर्तुं शक्नुमः, वयं नमस्कारः, सुप्रभातम् इत्यादिकं वक्तुं शक्नुमः। अनन्तरं एवं भवति, यदा सर्वे अध्यापकाः यदा तदा भवति प्रार्थनासभायां गच्छन्ति, सर्वे तत्रैव भवन्ति, छात्राः कदाचित् इतस्ततः भ्रमन्ति। तदा वयं किं वक्तुं शक्नुमः, हरि ओं भवन्तः कुत्र गच्छन्ति, तत्र आगच्छन्तु। लघु लघु वाक्यानां वयं यदा प्रयोगं कुर्मः, तदापि संस्कृत वातावरण निर्माणं भवति। अन्य अस्माभिः सार्धं भवन्ति, अन्य शिक्षकाः भवन्ति, तेषामपि ज्ञानं भवति, वो एषः तु संस्कृतेन वदति। तो एवं तेषाम् अपि तथा संस्कारः गच्छति, संस्कृतं वयं वक्तुं शक्नुमः, यतोहि तेषां श्रवणसंस्कारः जातः। सर्वे अध्यापकाः अस्माकं कक्षायां न आगमिष्यन्ति द्रष्टुम्, एषः संस्कृतं कथं पाठयति, एषः संस्कृतं वदति वा न वदति। अस्माभिः आत्मप्रदर्शनमपि करणीयम् अस्ति। तो विद्यालये यदा वयं बहिः भवामः, तदा वयं संस्कृतं वदामः बालैः सह। अनन्तरं किं भवति, प्रार्थनासभा भवति। तत्र कदाचित् वयं तथा कुर्मः, निर्धारणं कुर्मः यत् सप्ताहे एकवारम् अस्माकं कार्यक्रमः संस्कृतेन भवतु। तेनपि संस्कृत वातावरण निर्माणं भवति। यदा छात्राः भाषणं संस्कृतेन वदन्ति, सुविचारं संस्कृतेन वदन्ति, प्रतिज्ञां संस्कृतेन वदति, तेनपि संस्कृत वातावरण निर्माणं भवति। तो येन प्रकारेण अपि वयं संस्कृत वातावरण निर्माणं कर्तुं शक्नुमः। यथा तत्र सुविचारः लिखितः भवति, फलकं भवति, तत्र हिन्द्यां भवति, आङ्ग्ले भवति, तत्र विरोधः न करणीयं, संस्कृतेन भवति संस्कृते भवतु तथा न करणीयः। तथा सरलतया विनम्रेण वयं किं कर्तुं शक्नुमः, तत्र संस्कृतेन अपि सुविचारः लेखनीयः। सुभाषितं भवतु वा किमपि लेखः भवतु वा संस्कृतेन, तेनपि संस्कृतवातावरणं भवति। अनेन प्रकारेण बैग फ्री डे भवति,
स्यूतमुक्त दिवसः अपि भवति विद्यालयेषु। तदा सर्वे किं कुर्वन्ति, स्व विषये चिन्तयन्ति, यथा क्विज्, सैन्स् क्विज् कारयन्ति, किमपि किमपि कारयन्ति। तदा वयं संस्कृत अध्यापकाः संस्कृतगीत प्रतियोगितां कारयितुं शक्नुमः, तथा श्लोकोच्चारण प्रतियोगितां कर्तुं शक्नुमः, अन्ताक्षरी श्लोकान्ताक्षरी कर्तुं शक्नुमः, मया अपि कारितं तथा। तो बहु आनन्दः आगच्छति, तथा संस्कृतवातावरणं निर्माणम् अनेन प्रकारेण अपि भवति। संस्कृतसप्ताहस्य यदा संस्कृतसप्ताहः भवति तदापि वयं किं कर्तुं शक्नुमः, निबन्धलेखनप्रतियोगिताम् अपि कर्तुं शक्नुमः, तथा संस्कृतगीतप्रतियोगिताम् अपि कर्तुं शक्नुमः। यद् भवन्तः किम् अपि इच्छन्ति, संस्कृत विषय किमपि भवन्तः कारितुम् इच्छन्ति तद् कारितुं शक्नुमः। तेन किं भवति, संस्कृतवातावरणं निर्माणं भवति। तथा यदा प्रतियोगिता भवति तत्र किं कर्तुं शक्नुमः वयं, यदा निर्णयः भवति, यथा तेषां तथा रिसल्ट् आगच्छति, तदा अस्माकं आवश्यकता वर्तते यदा सामाजिकः अपि अस्माभिः सार्धं भवेत्। यदा वयं सामाजिकान् आवाहयामः तदा किं भवति, तेषामपि ज्ञानं भवति संस्कृतक्षेत्रे किं किं चलति, तेन तेषामपि भागिनी भवति। तो अनेन प्रकारेण अपि संस्कृतवातावरण निर्माणं विद्यालयेषु भवति। यन्त्रमाध्यमेन, यथा ध्वनिविस्तारकयन्त्रं भवति खलु, सर्वेषां विद्यालये तु अधुना संस्कृत ध्वनिविस्तारकयन्त्रं भवति। तो तत्र किं कर्तुं शक्नुमः, अस्माकं कृते आवश्यकता वर्तते 20 कलापूर्वं गच्छामः विद्यालयं, तदापि संस्कृत वातावरणनिर्माणं भवितुं शक्नोति। भवन्तः चिन्तयन्ति कथं भवितुं शक्नोति, 20 कलापूर्वं गच्छामः, संस्कृत वातावरणनिर्माणं कथं भवितुं शक्नोति। तो अहं वदामि, तत्र बालाः 1 होरा पूर्वं विद्यालयम् आगच्छन्ति, काले किं कुर्वन्ति, ते क्रीडन्ति, तत्र ते क्रीडन्ति, तदा किं कुर्मः वयं, तत्र गीतानि चालितुं शक्नुमः। तेन किं भवति, सर्वेषां श्रवणसंस्कारः भवति, संस्कृतेन अपि गीतानि भवन्ति। पथिकाः गच्छन्ति, राजमार्गे कश्चिदपि गच्छति, तेषामपि ज्ञानं भवति यत् संस्कृतेन गीतमपि भवति, तथा ते अपि शृण्वन्ति। तो अनेन अपि संस्कृतवातावरणनिर्माणं भवितुं शक्नोति। इतोपि शास्त्र अध्ययनस्य प्रेरणा, शास्त्र अध्ययनस्य प्रेरणा अपि अस्माभिः दातव्या। कथं दातुं शक्यते तथा वदामि। यथा अस्माकं पार्श्वे कदाचित् रिक्तकालः भवति, प्रायशः वयं अस्माकं पार्श्वे रिक्तकालः न भवति, तथापि मानवः कदाचित् विश्रान्तिं किञ्चित् श्रान्तः भवति, तदा वयं किं कुर्मः, आतपे विशामः, यदा तथा भवति, शैत्यं भवति, तदा किं कर्तुं शक्नुमः, तत्र उपविश्य एवं न्यूस् पेपर् पठन्ति, एवं सामान्यतः तथा कुर्वन्ति अध्यापकाः, तदा किमपि टिप्पणीपुस्तिकाः अन्वेषणम् अपि कुर्वन्ति। तथा न वदामि अहं रिक्ता भवन्ति, समापनं कुर्युः। जी जी। तो तथा तत्र ते शास्त्रं पठेयुः, तदा तेषामपि ज्ञानं भवति। यत् अध्यापिका यदा शास्त्रं पठति तदा अन्यजनानामपि ज्ञानं भवति। अनेन प्रकारेण अपि तथा छात्राः प्रेरिताः भवन्ति। तो अनेन प्रकारेण अस्माकम् आवश्यकता वर्तते यत् अस्माभिः छात्राः अपि पठनाय प्रेरणीयाः, तथा स्वयमपि अस्माभिः पठितुम् अग्रे वर्धनीयः। तथा कृत्वा अहं विरमामि। धन्यवादः। धन्यवाद आशा महोदया। विद्यालयेषु संस्कृतमय वातावरणं कथं भवेत्, कक्षायां कथं संस्कृतं भवेत्, तथा च कक्षातः बहिः संस्कृतस्य वातावरणं कथं भवेत् इति सम्यक् भवत्या प्रतिपादितं। निश्चयेन संस्कृतशिक्षणां कृते यत् पाठ्यं भविष्यति। सम्प्रति हिमाचल संस्कृत भारत्याः प्रान्त संगठन मन्त्री श्रीमान् नरेन्द्र महाभागाः अपि अस्माभिः सह युक्ताः सन्ति। अद्य महोदयस्य बहु व्यस्तः कार्यक्रमः आसीत्, परन्तु तथापि व्यस्ते कार्यक्रमे सति अपि अस्मिन् कार्यक्रमे आचार्य दिवाकर दत्त महोदयायै श्रद्धाञ्जलिम् अर्पयितुं महोदयाः युक्ताः सन्ति। अहं निवेदयामि साक्षात् एव श्रीमान् नरेन्द्र महाभागान् यत् महोदया अस्मिन् दिवाकर दत्त महोदयानां जयन्ती कार्यक्रमे तृतीय सत्रे महोदया संस्कृत ज्ञानां कृते उद्बोधनं प्रदास्यन्ति। नरेन्द्र महाभागः।
सन्ति? युक्ता आसीत्, कदाचित् संपर्कः अवरुद्धः। तो यावत् नरेन्द्र महोदयः युक्ता भवन्ति तावत् अहं पाण्डेय महाभागान् आह्वयामि यत् साररूपं एकेन पद्यद्वयेन वा किमपि महोदयः कथिष्यति पाण्डेय महाभागः। वस्तुतः दिवाकर दत्त महोदयानां या शिष्य मंडली अस्माभिः दृश्यते सा ज्ञापयति यत् कथं सः शिष्यं बोधितवान्। इदानीम् आचार्य केशव शर्मा, पुनः अन्यः केशव शर्मा, पंडित शालिग्राम शर्मा, एका उक्तवती अस्माकम् अनिता भगिनी, परमानंद शास्त्री महोदयाः, अहं मिलितवान् अस्मि तेन सार्धं। सः जाङ्गलायां भवति परमानंद, प्रायः इदानीं 85 वर्षीयः इति मन्ये सः परमानंद शास्त्री महोदयः। एतादृशाः शिष्याः सन्ति महोदयानां। तेन प्रतिभाति सः स्वजीवने कथं शिष्यान् प्रेरितवान्। अतः एतत् सर्वम् अस्माभिः अनुकरणीयम्। तेन शास्त्रेषु यत् किमपि अध्ययनं कृतं तत् सर्वं स्वशिष्येषु अर्पितम्। अतः शिष्याः एव तस्य प्रमाणभूताः। इदानीं तस्य यत् किमपि लेखनमस्ति तद् अस्माभिः पठनीयमस्ति, जीवने आचरणीयमस्ति। इदानीं नरेन्द्र महोदयः समागताः, तर्हि साक्षात् शृणुमः तं। स्वागतं महोदय। नमस्कारः। श्रूयते वा ध्वनि? आम् आम्। स्वागतम्, आगच्छतु। श्रूयते। किञ्चित् उच्चैः वक्तव्यम्। वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरम्। अद्य कश्चन ध्वनि शनैः आगच्छति, किञ्चित् उच्चैः वक्तव्यम्। इयरफोन् न स्वीकरणीयम्। इदानीम् आगच्छति वा? आगच्छति। आगच्छति। अद्य कश्चन सम्यक् संस्कृत युगपुरुषस्य स्मरणदिवसः। सः युगपुरुषः नाम आचार्य दिवाकर दत्त वर्यः, यस्य प्रेरणया वयं सर्वे अपि हिमाचल प्रदेशे प्रेरिताः। तेषां कर्तृत्वं, तेषां संस्कृतं प्रति समर्पणं, तेषां संस्कृतमयं जीवनं, तेषां संस्कृतार्थं जीवनं निश्चयेन यथा ज्येष्ठेभ्यः प्रेरणां ददाति तथा अस्माकं कृते अपि प्रेरणामेव ददाति, यूनां कृते अपि प्रेरणां ददाति, बालभ्यः अपि प्रेरणां ददाति। इदानीं हिमाचल प्रदेशे यत् संस्कृतस्य स्वरूपं वयं पश्यन्तः स्मः, अहं चिन्तयामि तस्य स्वरूपस्य आरम्भकर्ता, दृष्टिदाता, विचारकः, प्रसारकः निश्चयेन पूज्य दिवाकर दत्त वर्य एव अस्ति। यद्यपि यदा तेषां समये आसीत् आचार्य शालिग्राम वर्यः निश्चयेन समानरूपेण तैः सह कार्यं कृतवन्तः। एमे बहवः, दुर्गादत्त शास्त्री महोदय, बहूनां यदि वयं संस्मरणं पश्यामः, निश्चयेन तेषां ज्येष्ठानां प्रेरणया वयं हिमाचल प्रदेशे संस्कृतस्य एकं स्तरं आनेतुं शक्तवन्तः। तैः आरब्धं कार्यम् अस्माभिः इतोपि अग्रे नेतव्यम्। वयं यद्यद् इदानीं प्राप्तवन्तः तेन सन्तुष्टि न करणीया,
इतोपि संस्कृत क्षेत्रे बहूनि कार्याणि सन्ति यानि अस्माभिः सर्वैः अपि मिलित्वा करणीयानि सन्ति। अस्माकं सर्वेषां मिलित्वा यः प्रयासः संस्कृतस्य विकासस्य अस्ति, न तु संस्कृतज्ञा परञ्च समाजस्य अपि अस्माभिः स्नेहः प्राप्यते, समाजस्य अपि अस्माभिः सार्धं सर्वविधः सहयोगः अस्ति। अतः एव हिमाचल प्रदेशे या द्वितीया राजभाषा अभवत् तस्य यथा आनयनाय संस्कृतज्ञानां योगदानम् अस्ति, परञ्च स्वीकार्यता तु समाजस्य अस्ति। अतः समाजस्य संस्कृतज्ञानां द्वयोरपि यः मिलित्वा प्रयासः प्रचलति, निश्चयेन भविष्ये एकं नूतनं इतिहासं वयं स्रष्टुं शक्नुमः। इदानीम् अद्य यद् आचार्य दिवाकर महोदयस्य या जयन्ती अस्ति, एतस्य जयन्ती अवसरे भाषा अकादमी द्वारा ये कार्यक्रमाः प्रचलन्ति, प्रातःकाले अपि कार्यक्रमः एकः सम्पन्नः, पुनः कविसम्मेलनम् एकं सम्पन्नं, पुनः यः कार्यक्रमः अत्र महिलानामपि विशेषतया कश्चन सहभागः चिन्तितः। अहं चिन्तयामि एषा एव काचित् श्रेष्ठा श्रद्धाञ्जलिः अस्ति आचार्य दिवाकराय। प्रतिवर्षम् अहं स्मरामि, प्रतिवर्षं यदा कार्यक्रमः भवति तत्र गन्तुम् सर्वेषामपि अवसरः भवति। अस्मिन् वर्षे कोरोना काले अवसरः अस्माभिः न प्राप्तः, परञ्च वयम् ऑनलाइन स्ट्रीम यार्ड माध्यमेन अद्य वयं मिलिताः। निश्चयेन तेषां संस्मरणेन, तेषां प्रेरणया यत् कार्यं हिमाचल प्रदेशे आरब्धमस्ति, अद्य अहं तु निश्चयेन हर्षम् अनुभवामि। प्रत्यक्षरूपेण यथा तेषां योगदानम् आसीत्, परोक्षरूपेण अपि तेषां निश्चयेन अस्माकम् उपरि आशीर्वादः अस्ति। अस्माभिः इतोपि संस्कृत क्षेत्रे यद्यत् करणीयमस्ति तद्वयं सर्वे मिलित्वा कुर्मः। बालानां कृते अपि काचित् योजना अस्माभिः चिन्तनीया अस्ति, चिन्तितापि अस्ति, चिन्तनीया अपि अस्ति। बालानां कृते वयं बालानां मध्ये संस्कृतं वयं कथं नेतुं शक्नुमः, तदर्थं बालकेन्द्रम् इति एकः कश्चन आयामः, यत्र वयं मन्त्र स्तोत्र शिक्षणं बालेभ्यः कारयामः। संस्कृतं सर्वेषां, संस्कृतं सर्वत्र, सर्वेषां नाम बालानाम् अपि अस्ति। अतः बालेभ्यः अपि संस्कृत पठनस्य कश्चन अवसरः औपचारिकरूपेण अपि अनौपचारिकरूपेण अपि चिन्तनीय। यथा संस्कृत भारती द्वारा वयं बालकेन्द्राणि चालयामः बालेभ्यः, तथैव इदानीं हिमाचल सर्वकारद्वारा द्वितीयकक्षातः संस्कृत विषये या योजना क्रियमाणा अस्ति, निश्चयेन तया योजनया अपि हिमाचल प्रदेशः संस्कृतमयः भविष्यति। लघु लघु बालानां मुखे संस्कृतम् आगमिष्यति। लघु लघु बालाः मम नाम, भवता नाम, कुत्र गच्छति, किं करोति, सर्वविधमपि सम्भाषणं संस्कृतेन यदा करिष्यन्ति, तेन अस्माकं सर्वेषामपि कश्चन आनन्दः भविष्यति। बालाः यदि संस्कृतेन स्तोत्रं गायन्ति, संस्कृतेन मन्त्राणां गानं कुर्वन्ति, संस्कृतेन नृत्यं कुर्वन्ति, इत्युक्ते सर्वविधं यदि संस्कृतमयं वयं दृश्यं द्रष्टुम् इच्छामः, निश्चयेन सर्वकारमार्गेण अपि कश्चन प्रयासः प्रचलति, संगठनमार्गेण अपि कश्चन प्रयासः प्रचलति, भाषा अकादमी द्वारा अपि कश्चन प्रयासः प्रचलति। सर्वेषां प्रयासेन देवभूमि हिमाचल प्रदेशः देव भाषा संस्कृतमया भविष्यति इति तु निश्चयेन मम विश्वासः अस्ति। महिलानां कृते अपि किमपि मध्ये मध्ये कार्यक्रमाः चिन्तनीया। तत्र मन्त्रस्तोत्र शिक्षणं कथं भवितुमर्हति, वयं समाजे विविधानां कार्यक्रमाणाम् आयोजनं कथं कर्तुं शक्नुवन्ति। कारणं यदि महिला संस्कृतेन सम्भाषणं करोति, निश्चयेन तत् गृहं संस्कृत गृहं भवितुमर्हति। यस्मिन् गृहे महिला बालः द्वौ अपि संस्कृतेन सम्भाषणं कुरुतः, तद्गृहं संस्कृत गृहं निश्चयेन भविष्यति।
इत्युक्ते पुरुषप्रधानः देशः न, अत्र तु पुरुषप्रधानः अपि अस्ति, महिलाप्रधानः अपि अस्ति। अतः महिलानां मध्ये कार्यं, पुरुषाणां मध्ये कार्यं, बालानां मध्ये कार्यं, वृद्धानां मध्ये कार्यं अस्माभिः किञ्चित् इतोपि चिन्तनीयं भविष्यति। यदा सर्वत्र संस्कृतं भविष्यति, यदा सर्वेषां मध्ये संस्कृतं भविष्यति, तदा एषः विश्वगुरुपदम् अलङ्करिष्यति, तदा एषः देशः पुनः विश्वगुरु भविष्यति। निश्चयेन भारतदेशः विश्वगुरु संस्कृतमार्गेण भविष्यति। वयं तदर्थं यद्यद् अपेक्षितमस्ति तत् सर्वविधं कार्यं कुर्मः। एतेन कार्येण वयं सर्वे मिलित्वा एतं भारतदेशं पुनः विश्वगुरुपदं नयामः। अस्माकं तु एकः एव सङ्कल्पः अस्ति, पाठयेम संस्कृतं जगति सर्वमानवान् प्रापयेम भारतं सपदि परमवैभवम्। वयं परम वैभवपर्यन्तम् एतं भारतदेशं नेतुम् इच्छामः। तदर्थं तस्य नयनस्य विशिष्टं दायित्वम् अस्माकं हिमाचलीयानाम् अस्ति। किमर्थम् अहम् एतद् हिमाचलीयानाम् उक्तवान्? यदा सृष्टौ प्रलये महाप्रलये भवति, वयम् एकं पौराणिकं संस्मरणं यदि पश्यामः, यदा प्रलयः अभवत्, मनुना नौकाया बन्धनं कृतं पुराणकथानुसारेण, तर्हि कुत्र? मनाली मध्ये। यदा सृष्टेः पुनर्रचना अभवत्, यदि भारतदेशः पुनः संस्कृतमार्गेण परमवैभवपर्यन्तं पुनर्रचनापि हिमाचलतः संस्कृतमार्गेण भारतदेशः पुनः विश्वगुरुपर्यन्तं नयनस्य कार्यस्य आरम्भः अपि हिमाचलतः एव भविष्यति। अतः अस्माकम् उपरि विशिष्टं किञ्चित् एकं दायित्वम् अस्ति। सर्वे वयम् एतेन मार्गेण संस्कृतकार्यं कुर्वन्तः, संस्कृतिं वर्धयन्तः वयम् अग्रे अग्रे गच्छामः। संस्कृतं सर्वेषां भवतु, संस्कृतं सर्वत्र भवतु, तदर्थं वयं मिलित्वा प्रयासं कुर्मः। तत् सर्वकारस्य संस्था भवतु वा सामाजिकी संस्था या भवतु, कश्चन सर्वकारीयजनः भवतु, कश्चन कृषकः भवतु, आपणिकः भवतु, सर्वेषामपि अस्माकं समानदायित्वम् अस्ति। अतः वयं प्रथमतया सर्वे अपि भाषाभ्यासं कुर्मः। सर्वे संस्कृतस्य अभ्यासं कृत्वा स्वस्य गृहं, स्वस्य ग्रामं, स्वस्य नगरं, स्वस्य प्रदेशं संस्कृतमयं कृत्वा समग्र भारतदेशं संस्कृतमयं कर्तुम् अन्यान् अपि प्रेरयामः। स्वयमेव अपि तु वयं प्रेरिता स्म, भगवत् प्रेरणया वयं प्रेरिता। वयम् एतत् कार्यं यत् कुर्वन्तः स्म, तत् कार्यं राष्ट्र उत्थानति, तद् कार्यं संस्कृत विकासकार्यम् अस्ति, तद् कार्यं संस्कृतेः विकासकार्यमस्ति, तद् कार्यम् एकं श्रेष्ठं कार्यमस्ति। भगवता या कृपा अस्माकम् उपरि कृता अस्ति, निश्चयेन एषा कृपा अस्माभिः सार्धं दीर्घकालपर्यन्तं स्थास्यति। सर्वदा अस्माकम् उपरि ईश्वरः कृपालु भविष्यति। ईश्वर कृपया, ईश्वरस्य योजनया यद् ईश्वरः अस्माकं द्वारा कारयितुम् इच्छति, ईश्वरः तु निमित्तमात्रं कमपि अग्रे करोति। यदि संस्कृतस्य निमित्तमात्रं वयं स्म, तर्हि निश्चयेन वयं भगवता योजनया एतत् कार्यम् अग्रे अग्रे नयामः। यथा हिमाचले आचार्य दिवाकर दत्त महोदय विषमपरिस्थितिषु अपि कार्यं कृत्वा अस्माकं कृते एकं पथनिर्माणं कृतवान्। तस्मिन् पथि अस्माभिः अग्रे गन्तव्यमस्ति। अन्यान् अपि वयं सार्धं नयामः, अन्यान् अपि अस्मिन् सेवाकार्ये योजयामः। एतेन कार्येणैव वयं एतं प्रदेशं संस्कृतमयं कर्तुम् एकं सङ्कल्पं कुर्मः। निश्चयेन अस्माकं सर्वेषामपि एकः सङ्कल्पदिवसः अस्ति एषः आचार्य दिवाकर दत्त महोदयस्य जयन्ती। यद्यपि ते इच्छेरन्, निश्चयेन ते अपि जीवने विशिष्टेषु स्थानेषु उपवेष्टुं, परञ्च ते व्यक्तिगत मोहं परित्यज्य, व्यक्तिगत पदप्रतिष्ठां परित्यज्य, व्यक्तिगत एकम् इच्छां परित्यज्य संस्कृतस्य दृश्यम् उत्तमं कर्तुं, संस्कृतस्य
मार्गं प्रशस्तं कर्तुं संस्कृतमयं वातावरणं निर्मातुं संस्कृत पाठशाला महाविद्यालय रूपेण परिवर्तयितुं संस्कृत निमित्तं विविधाः योजनां कृत्वा ते बहु किमपि अस्माकं कृते कृत्वा दत्तवन्तः सन्ति। तेषां कृपा, तेषां यद् कार्यम् अस्माकं कृते तैः कृतम् अस्ति, अस्माकं कृते यः तैः मार्गः निर्मितः अस्ति, तस्य मार्गस्य अनुसरणं कृत्वा वयं सर्वे मिलित्वा अग्रे अग्रे गच्छामः। एतं भारतदेशं पुनः विश्वगुरुपर्यन्तं नयामः। यथा द्वितीयराजभाषा अवसरे हिमाचलप्रदेशस्य यद् वाक्यं ध्येयवाक्यं हिमाचल सर्वकारद्वारा निश्चितः अस्ति, देवभूमि हिमाचलं देवभाषा संस्कृतम्। अतः देवभूमि हिमाचल प्रदेशे देवभाषा संस्कृतस्य प्रचारः भवतु, प्रसारः भवतु। तदर्थं वयं मिलित्वा प्रयासं कुर्मः। मिलित्वा एतं संस्कृतभाषाम्, एतां हिमाचलीयां संस्कृतिं, संस्कृतस्य भारतस्य या संस्कृतिः अस्ति, या अस्माकं विशिष्टा एका परंपरा अस्ति, एतस्याः परंपरायाः बोधं कारयित्वा समाजं प्रेरयामः। समाजाय एकम् उत्तमं मार्गं प्रशस्तं कृत्वा वयं स्थापयामः। ईश्वरः यदा अवसरं पुनः कल्पयिष्यति, निश्चयेन पुनः आगत्य एतत् कार्यं संस्कृत कार्यं करणीयमेव अस्ति। अतः संस्कृत कार्यं कुर्वन्तः वयं सर्वे आनन्दम् अनुभवामः। अतः सर्वे मिलित्वा प्रयासं कृत्वा वयं देवभूमि हिमाचलं देवभाषा संस्कृतमयीं कुर्मः इति उक्त्वा विरमामि। नमो नमः। धन्यवाद महोदय। निश्चयेन संस्कृत युगपुरुषस्य आचार्य दिवाकरदत्त महाभागस्य स्वप्नं साक्षीकर्तुं हिमाचले वातावरणं निर्मितम् अस्ति, सर्वम् अनुकूलम् अस्ति। संस्कृत भारती भवतु वा संस्कृत अकादमी भवतु, भाषा अकादमी भवतु, अन्य संस्कृत शिक्षकाणां परिषदः अथवा संस्कृत महाविद्यालयानां संघः भवतु, सर्वे मिलित्वा कार्यं कुर्वन्तः सन्ति। निश्चयेन संस्कृतस्य युगः हिमाचले आगतः अस्ति। देवभूमि हिमाचलं देवभाषा संस्कृतं। निश्चयेन एतस्य ध्येयवाक्यस्य व्यवहारपथे प्रयोगः भविष्यति। तो सम्प्रति आचार्य दिवाकरदत्त महोदयानां पुनः स्मरणं कृत्वा तेषां कृते श्रद्धाञ्जलिं वयं दत्वा कार्यक्रमस्य समापनं कुर्मः। पाण्डे महाभागा, कार्यक्रमस्य अन्तिमे क्षणे स्मः। तो अहं हिमाचल भाषा कला संस्कृति अकादमी पक्षतः सर्वेषाम् उपस्थितानां विदुषां तथा अस्मत् भगिनीनां सर्वेषाम् अहं धन्यवादं व्यवहरामि। भविष्ये अपि सर्वासाम् एवमेव सहयोगः संस्कृतकार्ये आभासीय पटले भविष्यति, व्यवहारे अपि भविष्यति। एतत् कामये शान्ति मंत्र द्वारा अस्य कार्यक्रमस्य समापनं कुर्मः। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। ओम नमः सर्वेभ्यः। सर्वेषाम् अभिनन्दनं। धन्यवादः। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्, जयतु हिमाचल।